कुबेरो धनदश्रीदः राजराजो धनेश्वरः। धनलक्ष्मीप्रियतमो धनाद्यो धनिकप्रियः। दाक्षिण्यो धर्मनिरतः दयावन्तो धृतव्रतः। दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः। धान्यलक्ष्मी समराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। निधीश्वरो निरालम्बो निधीनां परिपालकः। नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः। नवनागासमाराध्यो नवसङ्ख्या प्रवर्तकः। मान्यश्चैत्ररथाधीशः महागुणगणान्वितः। याज्ञिको यजनासक्तः यज्ञभुक् यज्ञरक्षकः। राजचन्द्रो रमाधीशो रञ्जको राजपूजितः। विचित्रवस्त्रवेषाद्यः वियद्गमनमानसः। विजयो विमलो वन्द्यो वन्दारुजनवत्सलः। विरूपाक्षप्रियतमो विरागी विश्वतोमुखः। सर्वव्याप्तो सदानन्दः सर्वशक्तिसमन्वितः। सामदानरतसौम्यः सर्वबाधानिवारकः। सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः। समगानप्रियः साक्षाद्विभवश्रीविराजितः। अश्ववाहनसम्प्रीतो अखिलाण्डप्रवर्तकः। अव्ययोच्चनसम्प्रीतः अमृतास्वादनप्रियः। अलकापुरसंवासी अहङ्कारविवर्जितः। उदारबुद्धिरुद्दामवैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः व्यक्तो एमलविग्रहः। लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः। सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः। शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः। सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः। शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः। क्षमादिगुणसम्पन्नः शरण्यो दीनवत्सलः। परोपकारी पापघ्नः तरुणादित्यसन्निभः। दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः। विश्वख्यातो वीतभयः अनन्तानन्तसौख्यद। प्रातःकाले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने। तेन प्राप्नोति पुरुषश्रियं देवेन्द्रसन्निभम्। इति श्रीकुबेरस्तोत्रम्। कुबेरो धनदश्रीदः। राजराजो धनेश्वरः। धनलक्ष्मीप्रियतमो धनाद्यो धनिकप्रियः। दाक्षिण्यो धर्मनिरतः दयावन्तो धृतव्रतः। दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः। धान्यलक्ष्मी समराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। निधीश्वरो निरालम्बो निधीनां परिपालकः। नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः। नवनागासमाराध्यो नवसङ्ख्याप्रवर्तकः। मान्यश्चैत्ररथाधीशः महागुणगणान्वितः। याज्ञिको यजनासक्तः यज्ञभुक्यज्ञरक्षकः। राजचन्द्रो रमाधीशो रञ्जको राजपूजितः। विचित्रवस्त्रवेषाद्यः वियद्गमनमानसः। विजयो विमलो वन्द्यो वन्दारुजनवत्सलः। विरूपाक्षप्रियतमो विरागी विश्वतोमुखः। सर्वव्याप्तो सदानन्दः सर्वशक्तिसमन्वितः। सामदानरतसौम्यः सर्वबाधानिवारकः। सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः। समगानप्रियः साक्षाद्विभवश्रीविराजितः। अश्ववाहनसम्प्रीतो अखिलाण्डप्रवर्तकः। अव्ययोच्चनसम्प्रीतः अमृतास्वादनप्रियः। अलकापुरसंवासी अहङ्कारविवर्जितः। उदारबुद्धिरुत्तमवैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः व्यक्तो एमलविग्रहः। लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः। सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः। शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः। सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः। शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः। शमादिगुणसम्पन्नः शरण्यो दीनवत्सलः। परोपकारी पापघ्नः तरुणादित्यसन्निभः। दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः। विश्वख्यातो वीतभयः अनन्तानन्तसौख्यदः। प्रातःकाले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने। तेन प्राप्नोति पुरुषश्रियं देवेन्द्रसन्निभम्। इति श्रीकुबेरस्तोत्रम्। राजराजो धनेश्वरः। धनलक्ष्मीप्रियतमो धनाद्यो धनिकप्रियः। दाक्षिण्यो धर्मनिरतः दयावन्तो धृतव्रतः दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः। धान्यलक्ष्मी समराध्यो धैर्यलक्ष्मी विराजितः दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। निधीश्वरो निरालम्बो निधीनां परिपालकः। नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः। नवनागासमाराध्यो नवसङ्ख्याप्रवर्तकः। मान्यश्चैत्ररथाधीशः महागुणगणान्वितः। याज्ञिको यजनासक्तः यज्ञभुक् यज्ञरक्षकः। राजचन्द्रो रमाधीशो रञ्जको राजपूजितः। विचित्रवस्त्रवेषाद्यः वियद्गमनमानसः। विजयो विमलो वन्द्यो वन्दारुजनवत्सलः। विरूपाक्षप्रियतमो विरागी विश्वतोमुखः। सर्वव्याप्तो सदानन्दः सर्वशक्तिसमन्वितः। सामदानरतसौम्यः सर्वबाधानिवारकः। सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः। समगानप्रियः साक्षाद्विभवश्रीविराजितः। अश्ववाहनसम्प्रीतो अखिलाण्डप्रवर्तकः। अव्ययोच्चनसम्प्रीतः अमृतास्वादनप्रियः। अलकापुरसंवासी अहङ्कारविवर्जितः। उदारबुद्धिरुद्दामवैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः व्यक्तो एमलविग्रहः। लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः। सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः। शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः। सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः। शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः। क्षमादिगुणसम्पन्नः शरण्यो दीनवत्सलः। परोपकारी पापघ्नः तरुणादित्यसन्निभः। दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः। विश्वख्यातो वीतभयः अनन्तानन्तसौख्यद। प्रातःकाले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने। तेन प्राप्नोति पुरुषश्रियं देवेन्द्रसन्निभम्। इति श्रीकुबेरस्तोत्रम्। कुबेरो धनदश्रीदः राजराजो धनेश्वरः। धनलक्ष्मीप्रियतमो धनाद्यो धनिकप्रियः। दाक्षिण्यो धर्मनिरतः दयावन्तो धृतव्रतः दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः। धान्यलक्ष्मी समराध्यो धैर्यलक्ष्मी विराजितः दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः। नवनागासमाराध्यो नवसङ्ख्या प्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः। याज्ञिको यजनासक्तः यज्ञभुक्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाद्यः वियद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः। विरूपाक्षप्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिसमन्वितः। सामदानरतसौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः। समगानप्रियः साक्षाद्विभवश्रीविराजितः अश्ववाहनसम्प्रीतो अखिलाण्डप्रवर्तकः। अव्ययोच्चनसम्प्रीतः अमृतास्वादनप्रियः अलकापुरसंवासी अहङ्कारविवर्जितः। उदारबुद्धिरुत्तमवैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः व्यक्तो एमलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः। सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः। सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः। क्षमादिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः। दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यद। प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषश्रियं देवेन्द्रसन्निभम्। इति श्रीकुबेरस्तोत्रम्। अजराजो धनेश्वरः धनलक्ष्मीप्रियतमो धनाद्यो धनिकप्रियः। दाक्षिण्यो धर्मनिरतः दयावन्तो दृगवरतः दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः। धान्यलक्ष्मी समराध्यो धैर्यलक्ष्मी विराजितः दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागासमाराध्यो नवसङ्ख्याप्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनासक्तः यज्ञभुक् यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाद्यः वियद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिसमन्वितः सामदानरतसौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः समगानप्रियः साक्षाद्विभवश्रीविराजितः अश्ववाहनसम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोच्चनसम्प्रीतः अमृतास्वादनप्रियः अलकापुरसंवासी अहङ्कारविवर्जितः उदारबुद्धिरुद्दामवैभवो नरवाहनः किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः व्यक्तो एमलविग्रह लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः क्षमादिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभयः अनन्तानन्तसौख्यद। प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषश्रियं देवेन्द्रसन्निभम्। इति श्रीकुबेरस्तोत्रम्। कुबेरो धनदश्रीदः राजराजो धनेश्वरः धनलक्ष्मीप्रियतमो धनाद्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो धृगवरतः। दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः। धान्यलक्ष्मी समराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। निधीश्वरो निरालम्बो निधीनां परिपालकः। नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः। नवनागासमाराध्यो नवसङ्ख्या प्रवर्तकः। मान्यश्चैत्ररथाधीशः महागुणगणान्वितः। याज्ञिको यजनासक्तः यज्ञभुक्यज्ञरक्षकः। राजचन्द्रो रमाधीशो रञ्जको राजपूजितः। विचित्रवस्त्रवेषाद्यः वियद्गमनमानसः। विजयो विमलो वन्द्यो वन्दारुजनवत्सलः। विरूपाक्षप्रियतमो विरागी विश्वतोमुखः। सर्वव्याप्तो सदानन्दः सर्वशक्तिसमन्वितः। सामदानरतसौम्यः सर्वबाधानिवारकः। सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः। समगानप्रियः साक्षाद्विभवश्रीविराजितः। अश्ववाहनसम्प्रीतो अखिलाण्डप्रवर्तकः। अव्ययोच्चनसम्प्रीतः अमृतास्वादनप्रियः। अलकापुरसंवासी अहङ्कारविवर्जितः। उदारबुद्धिरुद्दामवैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः व्यक्तो एमलविग्रहः। लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः। सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः। शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः। सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः। शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः। शमादिगुणसम्पन्नः शरण्यो दीनवत्सलः। परोपकारी पापघ्नः तरुणादित्यसन्निभः। दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः। विश्वख्यातो वीतभयः अनन्तानन्तसौख्यद। प्रातःकाले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने। तेन प्राप्नोति पुरुषश्रियं देवेन्द्रसन्निभम्। इति श्रीकुबेरस्तोत्रम्। राजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाद्यो धनिकप्रियः। दाक्षिण्यो धर्मनिरतः दयावन्तो धृतव्रतः। दिव्यलक्षणसम्पन्नो दीनार्तिजनरक्षकः। धान्यलक्ष्मी समराध्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिः धर्मसंरक्षणोत्सकः। निधीश्वरो निरालम्बो निधीनां परिपालकः। नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः। नवनागासमाराध्यो नवसङ्ख्या प्रवर्तकः। मान्यश्चैत्ररथाधीशः महागुणगणान्वितः। याज्ञिको यजनासक्तः यज्ञभुक्यज्ञरक्षकः। राजचन्द्रो रमाधीशो रञ्जको राजपूजितः। विचित्रवस्त्रवेषाद्यः वियद्गमनमानसः। विजयो विमलो वन्द्यो वन्दारुजनवत्सलः। विरूपाक्षप्रियतमो विरागी विश्वतोमुखः। सर्वव्याप्तो सदानन्दः सर्वशक्तिसमन्वितः। सामदानरतसौम्यः सर्वबाधानिवारकः। सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः। समगानप्रियः साक्षाद्विभवश्रीविराजितः। अश्ववाहनसम्प्रीतो अखिलाण्डप्रवर्तकः। अव्ययोच्चनसम्प्रीतः अमृतास्वादनप्रियः। अलकापुरसंवासी अहङ्कारविवर्जितः। उदारबुद्धिरुद्दामवैभवो नरवाहनः। किन्नरेशो वैश्रवणः कालचक्रप्रवर्तकः। अष्टलक्ष्म्या समायुक्तः व्यक्तो एमलविग्रहः। लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः। सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः। शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः। सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः। शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः। क्षमादिगुणसम्पन्नः शरण्यो दीनवत्सलः। परोपकारी पापघ्नः तरुणादित्यसन्निभः। दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः। विश्वख्यातो वीतभयः अनन्तानन्तसौख्यद। प्रातःकाले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने। तेन प्राप्नोति पुरुषश्रियं देवेन्द्रसन्निभम्। इति श्रीकुबेरस्तोत्रम्।